अथ द्वितीयमाह्निकम् आत्मेन्द्रियार्थसन्निकर्षे ज्ञानस्य भावो भावश्च मनसो लिंगम् तस्य द्रव्यत्वनित्यत्वे वायुना व्याख्याते प्रयत्नायोगपद्याज्ञानायोगपद्याच्चैकम् प्राणापाननिमेषोन्मेषजीवनमनोगतीन्द्रियान्तरविकाराः सुखदुःखेच्छाद्वेषप्रयत्नाश्चात्मनोलिङ्गानि तस्य द्रव्यत्वनित्यत्वे वायुना व्याख्याते यज्ञदत्त इति सन्निकर्षे प्रत्यक्षाभावाद्दृष्टं लिङ्गं न विद्यते सामान्यतो दृष्टाच्च विशेषः तस्मादागमिकः अहमिति शब्दस्य व्यतिरेकान्नागमिकम् यदि दृष्टम् अन्वक्षमम् अहम् देवदत्तोऽहम् यज्ञदत्त इति दृष्ट्यात्मनि लिङ्गे एक एव दृढत्वात् प्रत्यक्षवत् प्रत्ययः देवदत्तो गच्छति यज्ञदत्तो गच्छतीत्युपचाराच्छरीरे प्रत्ययः सन्दिग्धस्तूपचारः अहमिति प्रत्यगात्मनि भावात् परत्र भावात् अर्थान्तरप्रत्यक्षः देवदत्तो गच्छति इत्युपचाराद्दभिमानात् तावच्छरीरप्रत्यक्षोऽहङ्कारः सन्दिग्धस्तूपचारः न तु शरीरविशेषाद् यज्ञदत्तः विष्णुमित्रयोर्ज्ञानं विषयः अहमिति मुख्ययोग्याभ्यां शब्दवत् व्यतिरेकाव्यभिचारात् विशेषसिद्धेर्नागमिकः सुखदुःखज्ञाननिष्पत्त्यविशेषाद्दैकात्म्यं व्यवस्थातो नाना शास्त्रसामर्थ्याच्च इति कणादसूत्रपाठे तृतीयाध्यायस्य द्वितीयमाह्निकम् इति तृतीयोऽध्यायः।